श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द दशकं 89 वृकासुरकथा भृगुपरीक्षणं च रमा जाने जाने यदिह तव भक्तेषु विभवो न सद्यः सम्पद्यः तदिह मदकृत्वा दशमिनां प्रशान्तिं कृत्वैव प्रदिशसि तदः काममखिलं प्रशान्तेषु क्षिप्रं न खलु भवदीये च्युतिकथा सद्यः प्रसादरुषितान् विधिशङ्करादीन् केचिद्विभो निजगुणानुगुणं भजन्तः भ्रष्टा भवन्ति बद कष्टमदीर्घदृष्ट्या स्पष्टं मृकासुर उदाहरणं किलास्मिन् शकुनिजः स तु नारदमेकदा त्वरिततोषम् अपृच्छदधीश्वरं स च दिदेश गिरीशम् उपासितुं न तु भवन्तम् अबन्धुम् असाधुषु तपस्तप्त्वा घोरं स खलु कुपितः सप्तमदिने शिरच्छित्वा सद्यः पुरहरमुपस्थाप्य पुरतः अतिक्षुद्रं रौद्रं शिरसि करदानेन निधनं जगन्नाथाद्वौरे भवति विमुखानां क्व शुभधीः मोक्तारं बन्धमुक्तो हरिणपतिरिव प्राद्रवत्सोऽथरुद्रं दैत्याद्भीत्यास्मदेवो दिशि दिशि वलते पृष्ठतो दत्तदृष्टिः तूष्णीके सर्वलोके तव पदमधिरोक्ष्यन्तम् उद्वीक्ष्य शर्वं दूरादेवाग्रतस्त्वं पटुवटुवपुषा तस्थिषे दानवाय भद्रं ते शाकुनेय भ्रमसि किमधुना त्वं पिशाचस्य वाचा सन्देहश्चेन्मदुक्तौ तव किमु न करोष्यङ्गुलीम् अङ्गमौलौ इत्थं त्वद्वाक्यमूढः शिरसि कृतकरः सोपतच्छिन्नपातं भ्रंशो ह्येवं परोपासितुरपि च गतिः शूलिनोऽपि त्वमेव भृगुं किल सरस्वती निकटवासिनस्तापसाः त्रिमूर्तिषु समादिशन् अधिगसत्वतां वेदितुम् अयं पुनरनादराद् उदितरुद्धरोषे विधौ हरेऽपि च जिहिंसिषौ गिरिजयाधृते त्वाम् अगात् सुप्तं रमाङ्गभुवि पङ्कजलोचनं त्वां विप्रे विनिघ्रदि पदेन मुदोत्थितस्त्वं सर्वं क्षमस्व मुनिवर्य भवेत् सदा मे त्वत्पादचिह्नमिह भूषणम् इत्यवादीः निश्चित्य ते च सुदृढं त्वयि बद्धभावाः सारस्वता मुनिवरा दधिरे विमोक्षं त्वामेवम् अच्युत पुनश्च्युतिदोषहीनं सत्त्वोच्चयैकतनुमेव वयं भजामः जगत्सृष्ट्यादौ त्वां निगमनिवहैर्वन्दिभिरिव स्तुतं विष्णो सच्चित् परमरस निर्द्वैतवपुषं परात्मानं भूमन् पशुपवनिता भाग्यनिवहं परीतापश्रान्त्यै पवनपुरवासिन् परिभजे सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।